अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः
तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहं अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान्
విద్యాబలే కీర్తిమతీం చ లక్ష్మీం యస్య ప్రసాదాత్ సతతం లభంతే తం నారసింహం శరణం గతోస్మి. బ్రహ్మా శివస్త్వం పురుషోత్తమశ్చ నారాయణోऽసౌ మరుతాం పతిశ్చ చంద్రార్కవాయువగ్నిమరుద్గణాశ్చ త్వమేవ తం త్వాం సతతం నతోస్మి. స్వప్నేపి నిత్యం జగతాం త్రయాణాం స్రష్టా చ హంతా విభురప్రమేయః త్రాతా త్వమేకః త్రివిధో విభిన్నః తం త్వాం నృసింహం సతతం నతోస్మి. ఇతి స్తుత్వా రఘుశ్రేష్ఠః పూజయామాస తం విభుం పుష్పవృష్టిః పపాతాసు తస్య దేవస్య మూర్ధని. సాధు సాధ్విత తం ప్రోచుః దేవా ఋషిగణైః సహ దేవావూచుః రాఘవేణ కృతస్తోత్రం పంచామృతమనుత్తమం పఠంతి ఏ ద్విజవరాః తేషాం స్వర్గస్తు శాశ్వతః. అహోబిలం నారసింహం గత్వా రామః ప్రతాపవాన్ నమస్కృత్వా శ్రీనృసింహం అస్తౌషీత్కమలాపతిం. గోవింద కేశవ జనార్దన వాసుదేవా విశ్వేశ విశ్వమధుసూదన విశ్వరూపా శ్రీపద్మనాభ పురుషోత్తమ పుష్కరాక్ష నారాయణ అచ్యుత నృసింహ నమో నమస్తే. దేవా సమస్తా ఖలు యోగి ముఖ్యాః గంధర్వ విద్యాధర కిన్నరాశ్చ యత్పాదమూలం సతతం నమంతి తం నారసింహం శరణం గతోస్మి. వేదాన్ సమస్తాన్ ఖలు శాస్త్రగర్భాన్ విద్యాబలే కీర్తిమతీం చ లక్ష్మీం యస్య ప్రసాదాత్ సతతం లభంతే తం నారసింహం శరణం గతోస్మి. బ్రహ్మా శివస్త్వం పురుషోత్తమశ్చ నారాయణోऽసౌ మరుతాం పతిశ్చ చంద్రార్కవాయువగ్నిమరుద్గణాశ్చ త్వమేవ తం త్వాం సతతం నతోస్మి. స్వప్నేపి నిత్యం జగతాం త్రయాణాం స్రష్టా చ హంతా విభురప్రమేయః త్రాతా త్వమేకః త్రివిధో విభిన్నః తం త్వాం నృసింహం సతతం నతోస్మి. ఇతి స్తుత్వా రఘుశ్రేష్ఠః పూజయామాస తం విభుం పుష్పవృష్టిః పపాతాసు తస్య దేవస్య మూర్ధని. సాధు సాధ్విత తం ప్రోచుః దేవా ఋషిగణైః సహ దేవావూచుః రాఘవేణ కృతస్తోత్రం పంచామృతమనుత్తమం పఠంతి ఏ ద్విజవరాః తేషాం స్వర్గస్తు శాశ్వతః. అహోబిలం నారసింహం గత్వా రామః ప్రతాపవాన్ నమస్కృత్వా శ్రీనృసింహం
अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि। साधु साध्वितं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत्कमलापतिं गोविन्द केशव जनार्दन वासुदेवा विश्वेश विश्वमधुसूदन विश्वरूपा श्रीपद्मनाभ पुरुषोत्तम पुष्कराट्ट नारायण अच्युत नृसिंह नमो नमस्ते। देवा समस्ता खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतां त्रयाणां स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि।
इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं विभुं पुष्पवृष्टिः पपातासु तस्य देवस्य मूर्धनि साधु साध्विततं प्रोचुः देवा ऋषिगणैः सह देवावूचुः राघवेण कृतस्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः इति श्रीरामविरचितं श्रीनृसिंह पञ्चामृतस्तोत्रं सम्पूर्णम्।